इदेदङ्केत्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् इतीदङ्केत्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् एदं शृणुयात् नित्यं यच्चापि परिकीर्तयेत् ययदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् ययदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् एदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् ययदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् ययदं शृणुयान् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः सोमुत्रेह च मानवः सोमुत्रेह च मानवः एदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः ययदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः ययदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् वेदान्तगो ब्राह्मणः स्यात् वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् क्षत्रियो विजयी भवेत् क्षत्रियो विजयी भवेत् वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धिश्चात् वैश्यो धनसमृद्धश्चात् वैश्यो धनसमृद्धश्चात् शूद्रः सुखमाप्नुयात् शूद्रः सुखमवाप्नुयात् शूद्रः सुखमाप्नुयात् शूद्रः सुखमाप्नुयात् शूद्रः सुखमाप्नुयात् शूद्रः सुखमाप्नुयात् शूद्रः सुखमवाप्नुयात् शूद्रः सुखमवाप्नुयात् शूद्रः सुखमवाप्नुयात् महाप्राणं फरद्रा शूद्रः सुखमाप्नुयात् शूद्रः सुखमवाप्नुयात् शूद्रः सुखमवाप्नुयात् वैश्यो धनसमृद्धिश्चात् शूद्रः सुखमवाप्नुयात् वैश्यो धनसमृद्धश्चात् शूद्रः सुखमवाप्नुयात् वैश्यो धनसमृद्धश्चात् शूद्रः सुखमवाप्नुयात् वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धिश्चात् शूद्रः सुखमवाप्नुयात् वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धश्चात् शूद्रः सुखमवाप्नुयात् वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धश्चात् शूद्रः सुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्मः धर्मार्थी प्राप्नुयात् धर्मः धर्मार्थी प्राप्नुयात् धर्मः अर्थार्थे चार्थमाप्नुयात् अर्थार्थी चार्थमाप्नुयात् अर्थार्थी चार्थमाप्नुयात् धर्मार्थे प्राप्नुयात् धर्ममर्थार्थे चार्थमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी कामानवाप्नुयात् कामी कामानवाप्नुयात् कामी प्रजार्थे प्राप्नुयात् प्रजाः प्रजार्थी चाप्नुयात् प्रजाः प्रजार्थे प्राप्नुयात् प्रजाः प्रजार्थी चाप्नुयात् प्रजाः प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान् यः सदोत्थाय भक्तिमान् यः सदोत्थाय भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः शुचिस्तद्गतमानसः
शुचिस्तद्गतमानसः भक्तिमान् यः सदोत्थाय शुचिः सद्गतिमानसः भक्तिमान् यः सतोत्थाय शुचिस्तद्गतमानसः भक्तिमान् यः सतोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य सहस्रं वासुदेवस्य नाम्नामेतत्प्रकीर्तयेत् नाम्नामेतत् प्रकीर्तयेत् भक्तिमान् यः सदोत्थाय शुचिः सद्गतिमानसः सहस्रं वासुदेवस्य नाम्नामेतत्प्रकीर्तयेत् भक्तिमान् यः सतोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नान्मेतत् प्रकीर्तयेत् भक्तिमान् यः सतोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नान्मेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलम् यशः प्राप्नोति विपुलम् यशः प्राप्नोति विपुलम् याति प्राधान्यमेव च याति प्राधान्यमेव च याति प्राधान्यमेव च यशः प्राप्नोति विपुलं याति प्राधान्यमेव च यशः प्राप्नोति विपुलं याति प्राधान्यमेव च यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति अचलां श्रियमाप्नोति अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् श्रेयः प्राप्नोत्यनुत्तमम् श्रेयः प्राप्नोत्यनुत्तमम् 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 अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति न भयं क्वचिदाप्नोति न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति वीर्यं तेजश्च विन्दति वीर्यं तेजश्च विन्दति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगान् द्युतिमान् रोगात्तदि भवत्यरोगोद्युतिमान् भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः बलरूपगुणान्वितः भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् रोगार्तो मुच्यते रोगात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् बद्धो मुच्येत बन्धनात् बद्धो मुच्येत बन्धनात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु भयान्मुच्येत भीतस्तु भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः मुच्येतापन्न आपदः मुच्येतापन्न आपदः भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान्यततिरस्त्याशु
दुर्गाण्यतरत्याशु दुर्गाण्यतितरत्याशु दुर्गाण्यतितरत्याशु पुरुषोत्तमः पुरुषोत्तमम् दुर्गाण्यततिरत्याशु पुरुषोत्तमम् दुर्गाण्यतितरत्याशु पुरुषोत्तमम् दुर्गाण्यतितरत्याशु पुरुषोत्तमम् त्वन्नाम सहस्रेण स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः नित्यं भक्तिसमन्वितः दुर्गाण्यततरत्याशु पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः दुर्गाण्यतितरत्याशु पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः दुर्गाण्यतितरत्याशु पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् न वासुदेवभक्तानाम् अशुभौ विद्यते क्वचित् न वासुदेवभक्तानाम् अशुभौ विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते जन्म मृत्युजरा व्याधि भयं नैवोपजायते न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः जेतात्मा युज्येतात्मा सुखक्षान्ति वेधति स्मृतिकीर्तिभिः श्रीधृतिस्मृतिकीर्तिभिः युज्येतात्मा सुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः युज्येतात्मा सुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मा सुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः
यमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मा सुखक्षान्तिश्रीधृतिस्मृतिकीर्तिभिः यमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मा सुखक्षान्तिश्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यम् न क्रोधो न च मात्सर्यं न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः न लोभो नाशुभामतिः न लोभो नाशुभामतिः भवन्ति कृतपुण्यानाम् भवन्ति कृतपुण्यानां भक्तानाम् पुरुषोत्तमे भक्तानां पुरुषोत्तमे भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे न क्रोधो न च मात्सर्यन्न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौस्य चन्द्रार्कनक्षत्रम् द्यौश्च चन्द्रार्कनक्षत्रं खन्दिशो भून्महो दधिः खन्दिशो भूर्महो दधिः खन्दिशो भूर्महो दधिः महो दधिः महो दधिः महो दधिः महो दौस्य दधिः चन्द्रार्कनक्षत्रम् खन्दिशो भूर्महो दधिः द्यौश्च चन्द्रार्कनक्षत्रं खन्दिशो भूर्भहो दधिः द्यौश्च चन्द्रार्कनक्षत्रं खन्दिशो भूर्भहो दधिः वासुदेवस्य वीर्येण वासुदेवस्य वीर्येण विधृतानि महात्मनः विधृतानि महात्मनः विधृतानि महात्मनः वासुदेवस्य वीर्येण विधृतानि महात्मनः वासुदेवस्य वीर्येण विधृतानि महात्मनः वासुदेवस्य वीर्येण विधृतानि महात्मनः द्यौस्य चन्द्रार्कनक्षत्रम् खन्दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः द्यौश्च चन्द्रार्कनक्षत्रं खन्दिशो भूर्भहो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः विधृतानि महात्मनः विधृतानि महात्मनः विधृतानि महात्मनः ससुरासुरगन्धर्वम् ससुरासुरगन्धर्वं सयक्षोरगराक्षसम् सयक्षोरगराक्षसं ससुरासुरगन्धर्वम् सयक्षोरगराक्षसम् ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदम् जगद्वशे वर्ततेदम् कृष्णस्य स चराचरम् कृष्णस्य सचराचरम् जगद्वशे वर्ततेदम् कृष्णस्य सचराचरम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् ससुरासुरगन्धर्वम् सयक्षोरगराक्षसम् जगद्वशे वर्ततेदम् कृष्णस्य सचराचरम् ससुरासुरगन्धर्वं सयक्षोरगराक्षसम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् ससुरासुरगन्धर्वं सयक्षोरगराक्षसम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः सत्त्वं तेजो बलं धृतिः इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवस्य कान्याहुः
वासुदेवस्य कान्याहुः वासुदेवस्य कान्याहुः क्षेत्रं क्षेत्रज्ञ एव च क्षेत्रं क्षेत्रज्ञ एव च क्षेत्रं क्षेत्रज्ञ एव च वासुदेवस्य कान्याहुः क्षेत्रं क्षेत्रज्ञ एव च वासुदेव वासुदेव वासुदेवा वासुदेवस्य वासुदेवात्मका वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः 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 प्रथमं परिकल्पतः प्रथमं परिकल्पितः प्रथमं परिकल्पितः प्रथमं परिकल्पतः प्रथमं परिकल्पतः प्रथमं परिकल्पतः सर्वागमानामाचारः प्रथमं परिकल्पतः सर्वागमानामाचारः प्रथमं परिकल्पतः सर्वागमानामाचारः प्रथमं परिकल्पतः आचारप्रथमो धर्मो आचारप्रभवो धर्मो आचारप्रभवो धर्मो आचारप्रथमो धर्मो आचारप्रधवो धर्मो आचारप्रधवो धर्मो धर्मस्य प्रभुरच्युतः धर्मस्य प्रभुरच्युतः धर्मस्य प्रभुरच्युतः आचारप्रथमो धर्मो धर्मस्य प्रभुरच्युतः आचारप्रथमो धर्मो धर्मस्य प्रभुरच्युतः आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः सर्वागमानामाचारप्रथमं परिकल्पतः आचारप्रथमो धर्मो धर्मस्य प्रभुरच्युतः सर्वागमानामाचारः प्रथमं परिकल्पतः आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः सर्वागमानामाचारः प्रथमं परिकल्पतः आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः आचारप्रथमो धर्मो धर्मस्य प्रभुरच्युतः आचारप्रथमो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा ऋषयः पितरो देवा महाभूतानि धातवः महाभूतानि धातवः ऋषयः पितरो देवा महाभूतानि धातवः ऋषयः पितरो देवा महाभूतानि धातवः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमञ्चेदम् जङ्गमाजङ्गमञ्चेदम् जगन्नारायणोद्भवम् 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 जङ्गमा जङ्गमञ्चेदम् जगन्नारायणोद्भवम् जङ्गमाजङ्गमञ्चेदम् जगन्नारायणोद्भवम् जङ्गमाजङ्गमञ्चेदम् जगन्नारायणोद्भवम् ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमञ्चेदम् जगन्नारायणोद्भवम् ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमञ्चेदम् जगन्नारायणोद्भवम् ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमञ्चेदम् जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यम् योगो ज्ञानं तथा साङ्ख्यम् योगो ज्ञानं तथा साङ्ख्यम् विद्या शिल्पादिकर्म च विद्याशिल्पादिकर्म च विद्याशिल्पादिकर्म च योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एतं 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 एतत् सर्वं सर्वं
एतत् सर्वं जनार्दनात् एतत् सर्वं जनार्दनात् एतत् सर्वं जनार्दनात् वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् सर्वं योगो जनार्दनात् ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतम् एको विष्णुर्महद्भूतम् एको विष्णुर्महद्भूतम् पृथग्भूतान्यनेकशः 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 एको विष्णुर्महद्भूतं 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 पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा त्रीन् लोकान् व्याप्य भूतात्मा त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः भुङ्क्ते विश्वभुगव्ययः भुङ्क्ते विश्वभुगव्ययः भुङ्क्ते विश्वभुगव्ययः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो इवं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् विष्णोर्व्यासेन कीर्तितम् इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् इवं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् इवं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद्यैच्छेत् पुरुषः पठेद् इच्छेत् पुरुषः पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्नुं सुखानि च श्रेयः प्राप्तुं सुखानि च श्रेयः प्राप्तुं सुखानि च पठेद्यैच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेदैच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् जगतः प्रभुमव्ययम् विश्वेश्वरमजं देवं जगतः प्रभुर्मव्ययम् विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम्
न ते यान्ति पराभवम् न ते यान्ति पराभवम् भजन्ति ये पुष्कराक्षन्न ते यान्ति पराभवम् भजन्ति ये पुष्कराक्षन्न ते यान्ति पराभवम् भजन्ति ये पुष्कराक्षन्न ते यान्ति पराभवम् विश्वेश्वरमदं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षन्न ते यान्ति पराभवम् विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षन्न ते यान्ति पराभवम् विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षन्न ते यान्ति पराभवम् न ते यान्ति पराभवन् वन्नमयिते न ते यान्ति पराभवन् न ते यान्ति यान्ति पराभवन् पराभवम् ओन्नमयिते न ते यान्ति पराभवम् ॐ नम इति न ते यान्ति पराभवम् ॐ नम इति अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमाम् पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् भक्तानामनुरक्तानाम् त्राता भवजनार्दन त्राता भवजनार्दन त्राता भवजनार्दन पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् त्राता भवजनार्दन पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् त्राता भवजनार्दन पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् त्राता भवजनार्दन श्रीभगवानुवाच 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 यो मान्नाम सहस्रेण यो मान्नाम सहस्रेण यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव स्तोतुमिच्छति पाण्डव स्तोतुमिच्छति पाण्डव यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन सोऽहमेकेन श्लोकेन सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयः स्तुत एव न संशयः सोऽहमेकेन श्लोकेन स्तुत एव न संशयः सोऽहमेकेन श्लोकेन स्तुत एव न संशयः सोऽहमेकेन श्लोकेन स्तुत एव न संशयः यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयवोन्नम इति स्तुत एव न संशय ओन्नम इति स्तुत एव न संशय ओन्नम इति श्रीव्यास उवाच श्रीव्यास उवाच श्रीव्यास उवाच वासनाद्वासुदेवस्य वासनाद्वासुदेवस्य वासितन्ते जगत्त्रयम् वासितन्ते जगत्त्रयम् वासितन्ते जगत्त्रयम् वासनाद्वासुदेवस्य वासितन्ते जगत्त्रयम् वासनाद्वासुदेवस्य वासितन्ते जगत्त्रयम् वासनाद्वासुदेवस्य वासितन्ते जगत्त्रयम् सर्वभूतनिवासोऽसि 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 वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तु ते सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते वासनाद्वासुदेवस्य वासितन्ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते
वासनाद्वासुदेवस्य वासितं ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते वासनाद्वासुदेवस्य वासितं ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते ಶ್ರೀ ವಾಸುದೇವ ನಮೋಸ್ತು ತವೋ ನಮ ಇತಿ वासुदेव नमोऽस्तु त ॐ नम इति श्रीवासुदेव नमोऽस्तु त ॐ नम इति ಶ್ರೀ ಪಾರ್ವತ್ಯುವಾಚ श्रीपार्वत्युवाच श्रीपार्वत्युवाच ಕೇನೋಪಾಯೇನ ಲಘುನಾ केनोपायेन लघुना केनोपायेन लघुना ವಿಷ್ಣೋರ್ನಾಮ ಸಹಸ್ರಕಂ विष्णोर्नाम सहस्रकम् विष्णोर्नाम सहस्रकम् ಕೇನೋಪಾಯೇನ ಲಘುನಾ ವಿಷ್ಣೋರ್ನಾಮ ಸಹಸ್ರಕಂ केनोपायेन लघुना विष्णोर्नाम सहस्रकम् केनोपायेन लघुना विष्णोर्नाम सहस्रकम् ಪಠ್ಯತೆ ಪಂಡಿತೈರ್ನಿತ್ಯಂ पठ्यते पंडितैर्नित्यम् पठ्यते पंडितैर्नित्यम् ಶ್ರೋತುಮಿಚ್ಛಾಮ್ಯಹಂ ಪ್ರಭೋ श्रोतुमिच्छाम्यहं प्रभो श्रोतुमिच्छाम्यहं प्रभो ಪಠ್ಯತೆ ಪಂಡಿತೈರ್ನಿತ್ಯಂ ಶ್ರೋತುಮಿಚ್ಛಾಮ್ಯಹಂ ಪ್ರಭೋ पठ्यते पंडितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो पठ्यते पंडितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ಕೇನೋಪಾಯೇನ ಲಘುನಾ ವಿಷ್ಣೋರ್ನಾಮ ಸಹಸ್ರಕಂ ಪಠ್ಯತೆ ಪಂಡಿತೈರ್ನಿತ್ಯಂ ಶ್ರೋತುಮಿಚ್ಛಾಮ್ಯಹಂ ಪ್ರಭೋ केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ಈಶ್ವರ ಉವಾಚ श्री ईश्वर उवाच श्री ईश्वर उवाच ಶ್ರೀರಾಮ ರಾಮ ರಾಮೇತಿ ರಮೇ ರಾಮೇ ಮನೋರಮೇ श्रीराम राम रामेति रमे रामे मनोरमे श्रीराम राम रामेति रमे रामे मनोरमे ಸಹಸ್ರಾಮ ತತ್ತುಲ್ಯಂ ರಾಮ ನಾಮ ವರಾನನೆ सहस्रनाम तत्तुल्यं राम नाम वरानने सहस्रनाम तत्तुल्यं राम नाम वरानने ಶ್ರೀರಾಮ ರಾಮ ರಾಮೇತಿ ರಮೇ ರಾಮೇ ಮನೋರಮೇ ಸಹಸ್ರನಾಮ ತತ್ತುಲ್ಯಂ ರಾಮ ನಾಮ ವರಾನನೆ श्रीराम राम रामीति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने ಶ್ರೀರಾಮ ನಾಮ ವರಾನನ ಓಂ ನಮ ಇತಿ श्रीरामनाम वरानन ओं नम इति श्रीरामनाम वरानन ओं नम इति ಶ್ರೀ ಬ್ರಹ್ಮೋವಾಚ श्रीब्रह्मोवाच श्रीब्रह्मोवाच ನಮೋಸ್ತ್ವನಂತಾಯ ಸಹಸ್ರಮೂರ್ತಯೇ नमोऽस्त्वनन्ताय सहस्रमूर्तये नमोऽस्त्वनन्ताय सहस्रमूर्तये ಸಹಸ್ರಪಾದಾಕ್ಷಿ ಶಿರೋರುಬಾಹವೇ सहस्रपादाक्षि शिरोरुबाहवे सहस्रपादाक्षि शिरोरुबाहवे ಸಹಸ್ರನಾಮ್ನೇ ಪುರುಷಾಯ ಶಾಶ್ವತೆ सहस्रनाम्ने पुरुषाय शाश्वते सहस्रनाम्ने पुरुषाय शाश्वते ಸಹಸ್ರಕೋಟಿ ಯುಗಧಾರಿಣೇ ನಮಃ सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः ಸಹಸ್ರಕೋಟಿ ಯುಗಧಾರಿಣ ಓಂ ನಮ ಇತಿ सहस्रकोटियुगधारिण ओं नम इति सहस्रकोटियुगधारिण ओं नम इति ಓಂ ಬ್ರಹ್ಮೋವಾಚ ನಮೋಸ್ತ್ವನಂತಾಯ ಸಹಸ್ರಮೂರ್ತಯೇ ಸಹಸ್ರಪಾದಾಕ್ಷಿರೋರುವಾಹವೇ ಸಹಸ್ರನಾಮ್ನೇ ಪುರುಷಾಯ ಶಾಶ್ವತೆ ಸಹಸ್ರಕೋಟಿ ಯುಗಧಾರಿಣೇ ನಮಃ ಸಹಸ್ರಕೋಟಿ ಯುಗಧಾರಿಣ ಓಂ ನಮ ಇತಿ ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये ನಮೋಸ್ತ್ವನಂತಾಯ नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिण ओं नम इति ಸಹಸ್ರಕೋಟಿ ಯುಗಧಾರಿಣ ಓಂ ನಮ ಇತಿ सहस्रकोटियुगधारिण ओं नम इति सहस्रकोटियुगधारिण ओं नम इति ಶ್ರೀ ಸಂಜಯ ಉವಾಚ श्रीसञ्जय उवाच श्रीसञ्जय उवाच ಯತ್ರ ಯೋಗೇಶ್ವರಃ ಕೃಷ್ಣೋ यत्र योगीश्वरः कृष्णो यत्र योगेश्वरः कृष्णो ಯತ್ರ ಪಾರ್ಥೋ ಧನುರ್ಧರಃ यत्र पार्थो धनुर्धरः
यत्र पार्थो धनुर्धरः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर् तत्र श्रीर्विजयो भूतिर् तत्र श्रीविजयो भूतिर् ध्रुवा नेतिर्मतिर्मम ध्रुवा नीतिर्मतिर्मम ध्रुवा नीतिर्मतिर्मम तत्र श्रीर्विजयो भूतिर्ध्रुवा नेतिर्मतिर्मम तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम यत्र योगेश्वरः कृष्णो अत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नेतिर्मतिर्मम यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच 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 अनन्याश्चिन्तयन्तो माम् अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते ये जनाः पर्युपासते ये जनाः पर्युपासते अनन्याश्चिन्तयन्तो मा ये जनाः पर्युपासते अनन्याश्चिन्तयन्तो मा ये जनाः पर्युपासते अनन्याश्चिन्तयन्तो मा ये जनाः पर्युपासते तेषां नित्याभियुक्तानाम् तेषां नित्याभियुक्तानां योगक्षेमौ वहाम्यहम् योगक्षेमं वहाम्यहम् तेषां नित्याभियुक्तानां योगक्षेमौ वहाम्यहम् तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याश्चिन्तयन्तो मा ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमौ वहाम्यहम् अनन्याश्चिन्तयन्तो मा ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याश्चिन्तयन्तो मा ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् विनाशाय च दुष्कृताम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय धर्म संस्थापनार्थाय संभवामि युगे युगे संभवामि युगे युगे धर्म संस्थापनार्थाय संभवामि युगे युगे धर्म संस्थापनार्थाय संभवामि युगे युगे धर्म संस्थापनार्थाय संभवामि युगे युगे परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय संभवामि युगे युगे परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय संभवामि युगे युगे परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय संभवामि युगे युगे आर्ताश्चिन्नाशिथिलाश्च भीताः आर्ता विषण्णाः शिथिलाश्च भीताः आर्ता विषण्णाः शिथिलाश्च भीताः घोरे जितव्याधिषु सत्तमानाः घोरेषु च व्याधिषु वर्तमानाः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रम् संकीर्त्य नारायण शब्दमात्रम् विमुक्त दुःखाः सुखिनो भवन्ति विमुक्त दुःखाः सुखिनो भवन्ति विमुक्त दुःखाः सुखिनो भवन्ति आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रम् विमुक्त दुःखाः सुखिनो भवन्ति
आर्ता विषण्णा शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति विमुक्तदुःखाः सुखिनो भवन्ति विमुक्तदुःखाः सुखिनो भवन्ति विमुक्तदुःखाः सुखिनो भवन्ति आर्ता विषण्णाश्चिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा कायेन वाचा मनसेन्द्रियैर्वा कार्येन वाचा मनसेन्द्रियैर्वा कार्येन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् बुद्ध्यात्मना वा प्रकृते स्वभावात् बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै करोमि यच्च सकलं परस्मै करोमि यच्च सकलं परस्मै नारायणेति समर्पयामि नारायणायेति समर्पयामि नारायणायेति समर्पयामि नारायणायेति समर्पयामि कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि कार्येण वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् बुद्ध्यात्मना वा बुद्ध्यात्मना वा प्रकृते स्वभावात् बुद्ध्यात्मना वा प्रकृते स्वभावात् बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि करोमि यच्च सकलं परस्मै नारायणायेति समर्पयामि करोमि यच्च सकलं परस्मै नारायणायेति समर्पयामि यदक्षरपरभ्रष्टं मात्राहीनं तु यद्भवेत् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च विसर्गबिन्दुमात्राणि पदपादाक्षराणि च विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनातिचातिरिक्तानि क्षमस्व पुरुषोत्तमः न्यूना न्यूनानि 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 चातिरिक्तानि क्षमस्व पुरुषोत्तमः न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परं पुरुषोत्तमः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः इति श्रीमहाभारते इति श्रीमहाभारते शतसहस्रिकायां संहितायां वैयासिक्यामनुशासन पर्वान्तर्गत గురుగారు ఇదంతా లేదండి संहितायां वैयासिक्यामनुशासन पर्वान्तर्गत वैयासिक्यामनुशासन पर्वान्तर्गत वैयासिक्यामनुशासन पर्वान्तर्गत वैयासिक्यामनुशासन पर्वान्तर्गत
वैयासिक्यामनुशासन पर्वान्तर्गत वैया पर्वान्तर्गत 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 वैया अनुशासनिक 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 पर्वणे अनुशासनिकपर्वणि अनुशासनिकपर्वणि मोक्षधर्मे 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 भीष्मयुधिष्ठिर संवादे भीष्मयुधिष्ठिरसंवादे भीष्मयुधिष्ठिरसंवादे भीष्मयुधिष्ठिर संवादे भीष्मयुधिष्ठिरसंवादे भीष्मयुधिष्ठिरसंवादे श्री विष्णोर्दिव्य सहस्रनाम स्तोत्रम् श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् नामैकोन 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 पंचशताधिक पञ्चशताधिक पञ्चशताधिक शततमोऽध्यायः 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 इति श्री महाभारते शतसहस्रिकायां संहितायां वैयासिक्यामनुशासन पर्वान्तर्गत अनुशासनिक पर्वणे मोक्षधर्मे भीष्मयुधिष्ठिर संवादे श्री विष्णोर्दिव्य सहस्रनाम स्तोत्रन्नामैकोन पंचशताधिक शततमोऽध्यायः इति श्रीमहाभारते शतसहस्रिकायां संहितायां वैयासिक्यामनुशासन पर्वान्तर्गत अनुशासनिक पर्वणि मोक्षधर्मे भीष्मयुधिष्ठिर संवादे श्रीविष्णोर्दिव्य सहस्रनाम स्तोत्रन्नामैकोन नामैकोन पञ्चाशताधिक शततमोऽध्यायः स्तोत्रं श्री विष्णु दिव्य सहस्रनाम स्तोत्रन्नामैकोन पंचशताधिक शततमोऽध्यायः श्रीविष्णोर्दिव्य सहस्रनाम स्तोत्रन्नामैकोन पञ्चाशताधिक शततमोऽध्यायः पञ्चशताधिक शततमोऽध्यायः श्री विष्णु दिव्य सहस्रनाम स्तोत्रन्नामैकोन पंचशताधिक शततमोऽध्यायः श्रीविष्णोर्दिव्य सहस्रनाम स्तोत्रैनामैकोन पञ्चशताधिक शततमोऽध्यायः इति श्री महाभारते शतसहस्रिकायां संहितायां वैयासिक्यामनुशासन पर्वान्तर्गत अनुशासनिक पर्वणे मोक्षधर्मे भीष्मयुधिष्ठिर संवादे श्री विष्णु दिव्य सहस्रनाम स्तोत्रन्नामैकोन पंचशताधिक शततमोऽध्यायः ओम श्री विष्णु सहस्रनाम स्तोत्रं संपूर्णम् तत्सद ओम तत्सत् सर्वं श्री कृष्णार्पणमस्तु ओम शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति दीर्घायुष्मान् भव दीर्घसुमङ्गली भव मनोवाञ्छाफलसिद्धिरष्टिष्टकाम्यार्थसिद्धिरस्तु पुत्र पौत्राभिवृद्धिरस्तु धनधान्य समृद्धिरस्तु तथास्तु।